हरि ओम विष्णु सहस्रनाम श्लोक नंबर 32, 291 इंद 300 नामद वरगु ई श्लोक शीघ्र कल्याणक्कागि भूत भव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः भूत भव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः भूत भव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः हरिः ॐ।